ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनषष्टितमः पाठः अथवा नवपञ्चाशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे यू स्त्रियाख्यौ क्षन्तव्यः शेषोऽघ्यसखी इति सूत्रमादाय अस्माभिः विमर्शः कृतः, क्रियमाणश्च वर्तते। सूत्रस्य अर्थः अस्माभिः दृष्टः यत् अनदिसंज्ञं ह्रस्वौ यौ इवर्णो वर्णौ तदन्तं सखिवर्जं घिसंज्ञं स्यात् इति। तत्र शेषग्रहणम् एतदर्थं यत् तत्र नदीत्वपक्षे अपि घिसंज्ञा यथा न स्यात्। ङितिह्रस्वश्च इत्यनेन या विकल्पेन ङितिपरतः ह्रस्व इकारान्तानाम् अथवा उकारान्तानाम् अपि नदीसंज्ञा या उच्यते पाक्षिकी, तर्हि नदीसंज्ञापक्षे अपि घिसंज्ञा समावेशः यथा न स्यात् तेन तत्र मतयै इति अनिष्टं रूपं न स्यात्। नदीत्वपक्षे अपि घिसंज्ञया आण्मद्याः इत्यनेन आडागमे वृद्धौ ततः घेर्ङिति इति गुणे सति अयादेशे मतयै इति अनिष्टं रूपं न भवेत्। तदर्थमत्र शेषग्रहणं कर्तव्यम्। तस्य उपायान्तरमपि दर्शितं यत् एकसंज्ञाधिकारात् सिद्धे, नाम तत्र उक्तं यत् आकडारादेका संज्ञा या परा अनवकाशा च, अतः एकसंज्ञाधिकारात् सिद्धे शेषग्रहणं स्पष्टार्थम् इति तत्र उक्तम्। तदनन्तरम् अस्माभिः ह्रस्वौ किम् इति, नाम सूत्रार्थे ह्रस्वौ इवर्णो वर्णौ एव अत्र घिसंज्ञां प्राप्नुतः सखिवर्जम् इति कुतः उक्तं? दीर्घस्यापि यथा घिसंज्ञा न स्यात्, पुनः घेर्ङिति इत्यनेन गुणादिकं न स्यात्, तेन वातप्रमये इति अनिष्टं रूपं यथा न स्यात्, परन्तु वातप्रम्ये इति यणयुक्तं रूपम् एव स्यात्। अतः दीर्घ ईकारान्तानां तु एतेन सूत्रेण नदीसंज्ञा न भवति इति अस्माभिः पठितम्। तत्र यू इति कुतः उक्तम्? अर्थात् इकारान्तानाम् उकारान्तानामेव घिसंज्ञा भवति इति कुतः उक्तम् इति चेत् ऋकारान्तानां शब्दानामपि घिसंज्ञा यथा न स्यात्। अन्यथा मातृशब्दात् ङे प्रत्यये परतः ऋवर्णस्य स्थाने अपि गुणः स्यात्, स च रपरः सन् अकारः स्यात्, मातरे इति अनिष्टं रूपं स्यात्। तदनन्तरं तत्र आङो नास्त्रियाम् इति सूत्रम् अस्माभिः पठितम्। घेः परस्य आङः न स्यात् अस्त्रियाम् इति तस्य अर्थः दृष्टः। तत्र उक्तं यत् आङ् इति टा इति प्रत्ययस्य संज्ञा भवति प्राचाम् आचार्याणां मते, या च सूत्रकारेण अत्र गृहीता वर्तते, प्रयुक्ता वर्तते।
ततः हरि टा स्थाने न णत्वे सति हरिणा इति रूपं सिद्धं भवति। तदनन्तरं तत्र अस्त्रियां किम् इति प्रत्युदाहरणम् अस्माभिः पठितम्। तत्र अणो न स्त्रियां नाम अयं न इति आदेशः स्त्रीलिङ्गे तु न भवति। तत्र तु मति आ इत्यवस्थायां यण भवति मत्या इति रूपं स्यात्। यदि तु अस्त्रियाम् इति नोच्येत तर्हि स्त्रीलिङ्गे अपि स्त्रीलिङ्गात् शब्दात् अपि परतः तत्र टा इत्यस्य न इति आदेशे सति मतिना इति अनिष्टं रूपं लब्धं स्यात्, यत्तु अस्माकं नापेक्षितं। ततः च तत्र वस्तुतः इदं प्रत्युदाहरणम् अस्माभिः अद्य पठनीयमासीत्, यस्य चर्चा मया अधुनैव कृता। भवतु तर्हि हरिणा इति रूपसिद्धिपर्यन्तः विचारः अस्माभिः गते पाठे पठितः। अयञ्च ऊनषष्टितमः पाठः आसीत्। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य षष्टितमः पाठः आरब्धः भवति। अस्मिन् पाठे तदेव अस्माभिः अधुनैव सर्वादौ प्रत्युदाहरणं द्रष्टव्यं वर्तते। अस्त्रियां किम्? अपि च गतपाठस्य अन्ते व्याख्यातुः पङ्क्तिः इत्थम् आसीत्। आङ् इति प्राचामाचार्याणां शास्त्रे संज्ञिता इत्यर्थः इति। संज्ञिता वा संज्ञेत्यर्थः इति वा वक्तव्यम्, एवं किल। संज्ञिता इति च प्रत्ययकरणे किं प्रयोजनं? संज्ञिता, तर्हि संज्ञिता का संज्ञिता इति भवति खलु जिज्ञासा। टा संज्ञिता इति वा? तर्हि टा नाम स्त्रीलिङ्गे स्वीक्रियमाणम् अस्ति वा इति, या सा संज्ञिता इति। अतः अत्र संज्ञेत्यर्थः इति पाठः ग्राह्यः इति अहं चिन्तयामि। अस्तु, अग्रे मध्ये इति कथयति। स्त्रियां तिन् मूले उक्तं खलु अस्त्रियां किं मत्या, तत्र व्याख्याता अपि किं कथयन् अस्ति तदपि पश्यामः। यद्यपि इदं प्रत्युदाहरणम् अस्माभिः विचारितमेव। कथयति स्त्रियां तिन् इति तिन्नन्तमतिशब्दस्य स्त्रीलिङ्गत्वाभावात्, मतिशब्दस्य स्त्रीलिङ्गत्वात् न भावः, अर्थात् न इत्यस्य अभावः, न इति भावः, नैव न अभावः इति न भावः इति, एवं रीत्या विच्छेदः। स्त्रीलिङ्गत्वात् नाम मतिशब्दस्य स्त्रीलिङ्गत्वं भवति इति कृत्वा न भावः नेति भावः, अर्थात् न इत्यस्य भावः, अर्थात् न इत्यस्य प्रवृत्तिः नेति न भवति इति भावः इति अत्र एषः भावः वर्तते अस्य प्रत्युदाहरणस्य, अथवा अस्त्रियां किम् इति प्रश्नस्य इति भावः। समीचीनं। ततः आङो न स्त्रियाम् इति सूत्रगतः एतावानेव विचारः अत्र भवति। इदानीं तृतीया विभक्तिः द्विवचनम् अस्ति। तत्र व्याख्याता कथयति हरिभ्याम्, अर्थात् भ्याम् इति प्रत्ययः भवति, मेलनीयं वर्तते तावदेव। हरिभ्याम् इति तृतीया द्विवचनान्तं पदं सिद्धं भवति। ततः हरिभिः, तत्र हरि इति शब्दात् भिस् प्रत्ययः भवति।
सस्य ऋत्वे विसर्गे सति हरिभिः इति रूपं सिद्धं भवति। तदनन्तरं चतुर्थी विभक्तेः उपक्रमः तत्र कथयति। हरि ए इति स्थिते अर्थात् ङे इति प्रत्ययः भवति चतुर्थ्यां वयं जानीमः, तस्य ए इति अवशिष्यते। हरि ए कथयति इति स्थिते घेर्ङिति सुपि च प्रकृते नैव नाम इति स्थिते सूत्रम् आरभ्यते। सूत्रमस्ति अग्रिमं किं घेर्ङिति इति। तस्य सूत्रस्य पदच्छेदः अस्माभिः आदौ द्रष्टव्यः। प्रकृते घेः इति एकं पदं वर्तते, षष्ठी विभक्तेः एकवचनान्तं भवति। घि इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं तत्र इदं पदं भवति। तदनन्तरं ङिति इति अग्रिमं पदं वर्तते। ङिति इति ङित् इति शब्दस्य तत्र सप्तमी विभक्तेः एकवचनान्तं पदं भवति। अग्रे कथयति सुपि च इत्यतः सुपि इति। एवं खलु, तस्य अनुवर्तनं भवति। अपि च किं कथयति, ह्रस्वस्य इत्यतः गुणः इति च अनुवर्तते। ह्रस्वस्य गुणः इत्येव सूत्रं, यच्च अस्माभिः पूर्वं पठितम्। एवं किल। अग्रे कथयति तदाह घिसंज्ञकस्येत्यादिना। मूले सूत्रार्थं वयं पश्यामः। तत्र उक्तं घिसंज्ञकस्य ङितिसुपि गुणः स्यात्। नाम घिसंज्ञा कस्य भवति इति शेषोघ्यसिकि इत्यनेन सूत्रेण अस्माभिः ज्ञातं वर्तते। एवं खलु। तस्य नाम तादृशस्य घिसंज्ञकस्य ङिति परतः ङित् प्रत्ययाः के सन्ति सुप्सु, तानपि वयं जानीमः। अतः ङिति परतः तत्र गुणः स्यात् इत्युच्यते। अग्रे कथयति व्याख्याता यणोपवादः नाम यणप्राप्तः भवति हरि ए इत्यवस्थायां, यतः यणः सर्वाणि अपि निमित्तानि अत्र वर्तन्ते एव। परन्तु यणं प्रबाध्य इदं प्रवर्तते, गुणः यणं प्रबाध्य तत्र एवं गुणः प्रवर्तते। सत्यं, हरि ए इत्यवस्थायां यण खलु प्राप्तः, तं प्रबाध्य गुणः प्रवर्तते। अतः हरे ए कथयति अग्रे हरय इति कथयति व्याख्याता गुणे अयादेशे। नाम हरे इत्यत्र यः एकारः अस्ति तस्य हरि इत्यत्र यः इकारः तस्य गुणः, तदनन्तरम् एचोयवायावः इत्यनेन हरय ए हरये इति रूपं सिद्धं भवति। एचोयवायावः इति सूत्रपठनसमये अपि अस्माभिः इदमेव उदाहरणं तत्र स्वीकृतमासीत् मूले इति भवन्तः स्मरेयुः। समीचीनम्। इदानीम् अग्रे प्रत्युदाहरणं चर्च्यते व्याख्यात्रा, परन्तु मूले इतोपि कानिचन प्रत्युदाहरणानि सन्ति, तानि आदौ वयं पश्यामः क्रमशः। तत्र पृच्छति आदौ किं घेः किं सख्ये इति। नाम घिसंज्ञकस्य एव ङितिसुपि परतः गुणः भवति। यस्य तु घिसंज्ञा नास्ति तस्य तु तत्र गुणः न भवति। यथा सखिशब्दः वर्तते,
ह्रस्व इकारान्तः। एवं खलु। तस्य तु घिसंज्ञा नास्ति। कुतः? शेषो घ्यसखी इति सूत्रे असखी इति निषेधात्। तस्य च सखिवर्च्यम् इति अर्थः अस्माभिः दृष्टः। नाम सखिशब्दस्य सतः इकारान्तस्यापि तत्र घिसंज्ञा न भवति इति कृत्वा घिसंज्ञां निमित्तीकृत्य अत्र घेर्ङिति इति कार्यमपि न भवति। अतः तत्र सखी ए इत्यवस्थायां तत्र यण् एव भवति, सख्ये इति रूपं सिद्धं भवति। अपि च इकारान्तात् परतः यदा ङितप्रत्ययः भवति तदा एव गुणः। यदा तु ङितप्रत्ययः परतः न भवति तदा गुणः न भवति इति अग्रे कथयति। ङिति किम् इति पृच्छति। हरिभ्याम् अर्थात् तत्र भ्याम् इति प्रत्ययः परतः वर्तते, सः तु न ङित्। अतः अत्र हरि इत्यस्य इकारस्य सतः अपि घिसंज्ञकस्य गुणः न भवति, हरिभ्याम् इत्येव भवति इति। ततः अग्रे पृच्छति सुपि किम्। एवं खलु। नाम तत्र सुपि च इत्यतः सुपि इत्यस्य अनुवर्तनं खलु स्वीकृतम्। एवं किल। तत्र व्याख्याता अपि कथयन् अस्ति पट्वीति। नाम सुपि किं पट्वीति मूले पश्यन्तु। पट्वी इति उदाहरणं दत्तं। नाम परतः तस्मात् इकारान्तात् वा उकारान्तात् वा परतः ङित् कः अपेक्षितः? सुबेव अपेक्षितः। सुभिन्नाः प्रत्ययाः अपि बहवः अन्ये सन्ति ये ङितः भवन्ति। अतः परतः सुब् ङित् एव अपेक्षितः, असुप् ङित् तु नापेक्षितः इति कृत्वा एव सुपि च इत्यतः सुपि इति अत्र आनीयते पदम्। तथा चेत् पट्वी इत्यत्रापि गुणः स्यात् इति तत्र कथयति व्याख्याता। वोतो गुणवचनात् इति ङीष्। अत्र मूलशब्दः भवति पटु इति उकारान्तः। उकारान्तानामपि घिसंज्ञा उक्ता खलु। घिसंज्ञा अस्ति। तस्मात् स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययः विधीयते। ङीषः इ इति अवशिष्यते। पटु इ तदनन्तरं यण् भवति। पट् व इ पट्वी तदनन्तरं तत्र सुप्रत्ययः आगच्छति। तस्य हल्ङ्यादिना नाम हल्ङ्याभ्यो दीर्घात् सुदिस्य वृक्तं हल् इत्यनेन सूत्रेण लोपः भवति। पट्वी इत्येव तत्र अवशिष्यते। समीचीनं। तत्र कथयति अग्रे व्याख्याता। तस्य ङित्वे अपि कस्य ङीषः नाम ङीष् यः वर्तते सः ङित् अस्ति एव खलु। अतः तस्य ङित्वे अपि सुप्त्वाभावात् नाम सः ङित् अस्ति सत्यं, परन्तु सः सुप् नास्ति, तस्मिन् सुप्त्वं नास्ति। कथयति सुप्त्वाभावात् तस्मिन् परतः न गुणः इत्यर्थः। नाम सः यदा परतः भवति ङीप् तदा पटु इति शब्दस्य गुणः न भवति। अन्यथा सुपि इति न स्वीक्रियेत तर्हि यस्मिन् कस्मिन्नपि इति परतः गुणः स्यात्, अत्रापि गुणः स्यात्, उकारस्य ओकारः स्यात्। पटो इ इत्यवस्थायाम् अवादेशे च सति पटवी इति रूपम् अनिष्टं स्यात्। पटवी इति रूपं तु नापेक्षितं, परन्तु पट्वी इति यणसहितं रूपमेव अस्माकम् अपेक्षितम्। समीचीनम्। ततः अत्र तत्र मूले प्रत्युदाहरणानि यानि उक्तानि एतत् सूत्रसम्बद्धानि तानि सर्वाणि अपि सम्पन्नानि।
इदानीम् अस्माभिः तत्र पञ्चमी विभक्तिः प्रवेष्टव्या वर्तते। ततः चतुर्थी विभक्तेः द्विवचने किं रूपं भवति इति चेत् हरिभ्याम् इत्येव भवति इत्यपि स्मर्तव्यम्। बहुवचने तु भ्यस् इति प्रत्ययः भवति, अतः हरिभ्यः इति रूपं बहुवचने च सिद्धं भवति इत्यपि स्मर्तव्यम्। पञ्चमी विभक्तेः विषये अग्रे पठिष्यते। तत्र ततः प्राक् नाम पञ्चमी विभक्तेः इकारान्त पञ्चमी विभक्तेः निरूपणात् प्राक् कश्चन विचारः अत्र उद्ग्रन्थस्थः व्याख्यात्रा लिख्यमानः वर्तते। अस्य उद्ग्रन्थस्य विचारमादायापि वयं किञ्चित् पठामः, यथामति अग्रे शृणुमः, अवगन्तुं च यत्नं कुर्मः। शब्देन्दुशेखरग्रन्थस्य विचारः अग्रे उपस्थाप्यमानः वर्तते। अतः तत्र मूलसम्बद्धः यावान् विचारः सः तु अस्माभिः सर्वोऽपि स्पष्टीकृतः एव। अग्रिमस्य अपि विचारस्य वयं स्पष्टीकरणं कर्तुं शक्नुमः। अग्रिमे अस्मिन् विचारे यानि यानि सूत्राणि एतावता न पठितानि तेषां यदि पूर्वमेव अथवा तत्समये एव किञ्चित् सूत्रार्थविचारमपि कुर्मः, अपि च पठितां व्यवस्थां च सम्यक्तया स्मरामः, तर्हि शेखरग्रन्थस्थः विचारः अपि अग्रे यः क्रियमाणः वर्तते तस्यापि अवगमनं भविष्यति। तथापि यदि अवगमनं न स्यात् तर्हि अपि यावच्छक्यं यावद्वा अवगमनं भवति तावद्वा अत्र श्रोतव्यं। श्रवणसंस्कारेण तत्र कश्चन अस्माकं लाभः एव वर्तते। अस्तु, अग्रे कथयति। न च घेर्ङि इत्येव सूत्र्यताम्। पूर्वपक्षी कथयति यत् घेर्ङि इत्येव सूत्रं भवतु। इदग्रहणं न कर्तव्यम् इति कथयति अग्रे। नाम घेर्ङि इति एतावदेव वदतु। इत् नाम न इति यस्य सः ङित् तस्मिन् ङिति इत् ग्रहणं कृत्वा सार्धैकमात्रायाः अत्र वर्धनं मास्तु, गौरवं मास्तु। घेर्ङि एतावदेव उच्यताम्। एवं खलु? तर्हि तत्र उच्यते यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया ङकारादौ सुपि इत्यर्थलाभादिति वाच्यं। नाम एतत् पूर्वपक्षिणा एव उच्यमानं वर्तते। पूर्वपक्षः एव अयं। नाम घेर्ङि इति सूत्रम् एव वदतु। तत्र तदन्तविधेः अपवादपरिभाषा या अस्माभिः पूर्वं श्रुता, यस्मिन् विधिस्तदादावल्ग्रहणे इति, तया परिभाषया एव ङकारादौ सुपि परतः तत्र घेः गुणः स्यात् इति अर्थः अस्माकं सविधे उपलब्धो भविष्यति। अतः इत्ग्रहणेन किं प्रयोजनं? घेर्ङि इत्येव उच्यताम्। समीचीनं, परन्तु तस्य कृते उच्यते एवं न वक्तव्यम् इति। एतावता पूर्वपक्षः अयं, स च अयं पक्षः भवतः न युज्यते इति तस्य कृते इदमपि अस्मिन् वार्तिके एव उक्तम्। इदानीम् अग्रे प्रतिपाद्यते उत्तरपक्षिणा। नाम इदं कुतः न युज्यते तत् कथयति। एवं सति नाम यथा भवता उच्यमानं वर्तते तथा सति, नाम घेर्ङि इत्येव सूत्रं भवतु इति यत् भवता उच्यमानम् अस्ति। कथयति आण् नद्याः इत्यत्रापि ङि
इत्येव अनुवृत्तौ। तर्हि अष्टाध्याय्यां गेहरङिति इति सूत्रानन्तरम् आणनद्याः इति सूत्रं भवति तत्रैव तस्मिन्नेव क्रमे तस्मिन्नेव पादे। सम्यक्। तर्हि कथयति इत्यत्रापि ङित्येव अनुवृत्तौ, नाम तत्र ङित् इत्यस्य एव अनुवर्तनं भवति। सम्यक्। ततः कथयति ङकारादेः आमः आड् विधीयते। नाम वस्तुतः तत्र आण्णद्याः इत्यस्य सूत्रस्य अर्थः कः तदत्र ज्ञातव्यं भवति। एवं खलु। तत्र ङितां तत्र नदिसंज्ञकात् परतः ङिताम् आडागमः स्यात्। नद्याः आट्, एवं खलु। नदिसंज्ञकात् शब्दात् परतः ङित् सुप ङितः सुपः ये वर्तन्ते तेषाम् आडागमः भवति। आटः आ अवशिष्यते। स च यस्य यस्य ङितः उच्यते तस्य तस्य आद्यवयवत्वेन आगत्य तिष्ठति। समीचीनम्। आम्, तर्हि इति सूत्रार्थः तत्र ङित् इत्यनुवर्तते। अतः एवं रीत्या सूत्रार्थः उच्यते आणनद्याः इत्यत्र। यदा घेर्ङिति इति सूत्रं भवति तदा। सम्यक्। अग्रे कथयति ततश्च मत्याम् इत्यत्र आणन स्यात्। नाम यदि ङित् ग्रहणं न कुर्मः, ङि इत्येव ग्रहणं कुर्मः, तर्हि मत्याम् इत्यत्र तु आडागमः एव न स्यात्। इदानीम् अत्र आणन स्यात् अर्थात् आट् न स्यात्, सन्धिवशात् णकारः श्रूयते। इदानीमत्र अस्माभिः मत्याम् इत्यस्य रूपसिद्धिः किञ्चित् द्रष्टव्या भवति। यदि अत्रत्यः विचारः अवगन्तव्यः तर्हि मत्याम् इत्यत्र मति शब्दात् ङि प्रत्ययः विधीयते। तत्र एषः यः ङि अस्ति तस्य स्थाने आम् इति आदेशः भवति। ङेरां नद्यां नीभ्यः इति ङि स्थाने आम् इति आगच्छति। मति आम। तदनन्तरम् आणनद्याः इत्यनेन सूत्रेण एषः यः आम् अस्ति, यः ङि स्थाने आगतः वर्तते, यश्च स्थानिवद्भावमाश्रित्य तत्र ङित्वमपि भजते। अतः अस्य ङितः आडागमः भवति। आटः आ अवशिष्यते। स च अस्य ङितः आमः आद्यवयवत्वेन आगत्य तिष्ठति। अतः तत्र स्थितिः जायते मति आ आम्। तदनन्तरम् आड्रूपः यः एषः आ, आम् च यः परतः वर्तते, तत्र विद्यमानः यः आ, अनयोः द्वयोः सवर्णदीर्घः भवति, सवर्णदीर्घसन्धिः भवति। ततः मति आम्, तदनन्तरं यण् भवति। मत् य आम्, मत्याम् इति रूपं सिद्धं भवति। प्रकृते मति आम् इत्यवस्थायाम् अपि यणि सति मत्याम् इति रूपं सिद्ध्यति खलु। किमर्थम् अत्र आडागमः कर्तव्यः? यतोहि आटि सति ततः पुनः सवर्णदीर्घे सति आम् इत्येव खलु लभ्यते, वा न वा? आम् इत्येव यदि लभ्यते तर्हि पुनः किमर्थं तत्र वृथा आडागमः कर्तव्यः इति चेत्
तत्र आडागमः एतदर्थं क्रियते यत् ङि इत्यस्य स्थाने यदा आम् इति आदेशः क्रियते तदा आमि परतः तत्र ह्रस्वनद्यापो नुट् इत्यनेन सूत्रेण नुडागमः यथा न स्यात्, यथा षष्ठीविभक्तेः बहुवचने भवति। यदि आम् इति आदेशानन्तरम् अत्रापि नुडागमः स्यात् तर्हि मति न आम्, मति नाम्, तदनन्तरं नामि इत्यनेन दीर्घोऽपि स्यात्, मतीनाम् इति रूपं सप्तमी विभक्तेः एकवचने अपि स्यात्। कृते तु आडागमे तत्र यः द्वयोः स्थाने नाम आटः आ आमः च आ अनयोः द्वयोः स्थाने यः सवर्णदीर्घेण लभ्यते एकादेशः आ, सः आ पूर्वान्तवद्भावेन आट्वत् भवति। आड्वत् भवति इति कृत्वा इदानीं मतिशब्दात् परतः आम् न लभ्यते, परन्तु आटः आलभ्यते। आटः आलभ्यते इति कृत्वा अधुना अत्र आटिपरतः ङेरां नद्यां निभ्यः इत्यनेन तत्र नैव ह्रस्वनद्यापो नुट् इत्यनेन नुडागमः कर्तुं न शक्यते। अतः मतीनाम् इत्यादीनि अनिष्टानि रूपाणि अपि अत्र न लभ्यन्ते। मत्याम् इति अणुयुक्तमेव रूपं लभ्यते। अतः अत्र आटः आवश्यकता भवति, आडागमश्च विधीयते इति मत्याम् इत्यस्य रूपसिद्धिः वर्तते। या च इतोपि विस्तरेण अस्माभिः तत्र इकारान्तस्त्रीलिङ्गप्रकरणे पठिष्यते अग्रे मूले एव। अस्तु, एषा रूपसिद्धिः यदि ज्ञाता तर्हि अत्र किं कथयितुम् इष्यमाणं वर्तते सोऽपि विषयः स्फुटः भवति। किं कथयति पश्यन्तु। ततश्च अर्थात् यदि घेर्ङि इति एतावदेव सूत्रं वर्तते तर्हि मत्याम् इत्यत्र आण् न स्यात्। नाम मत्याम् इत्यत्र यथा अस्माभिः मति आम् इत्यवस्थायाम् आडागमः विहितः, सः आडागमस्तु घेर्ङि इति एतावति एव सूत्रिते न स्यात् इति। कुतः कथयति? आमः ङादित्वा भावात् इति। नाम आम् यः वर्तते सः आम् ङादिः नास्ति, तस्य आदौ ङकारः नास्ति, अतः। एवं खलु? तर्हि तत्र उच्यते, भोः कथं ङादित्वं नास्ति? अधुनैव भवता तस्य ङित्वम् आश्रित्य तत्र तस्य आमः आडागमः खलु विहितः। तर्हि घेर्ङि इति यदि सूत्रं कुर्मः तर्हि तत्र ङादित्वं कथम् अपहतं भवति आमः इत्युच्यते इति शङ्का अत्र जायते। तदेव अग्रे कथयति। नाम घेर्ङि इत्यनेन घेर्ङि इति एतावदेव यदि उच्यते तर्हि ङादित्वम् आमः न लभ्यते। घेर्ङिति इति यदि इद्ग्रहणं क्रियते तर्हि तु आमः ङित्वं लभ्यते ग्रहणसामर्थ्यात्। तदग्रे वक्ष्यते। तर्हि तत्र शङ्क्यते, किं घेर्ङि इति सूत्रं यदा क्रियते तावती एव सूत्रे सति किम् अत्र स्थानिवद्भावेन आमि ङित्वारोपः कर्तुं न शक्यते वा? तत्र कथयति अग्रे, न च स्थानिवद्भावेन ङादित्वं शङ्क्यम् इति। नाम स्थानिवद्भावेन घेर्ङि इत्येव यदि सूत्रं कृतं तर्हि ङादित्वम् आमः न शङ्क्यम् इति। नाम तस्य स्थानिवद्भावेन ङिद्धर्मः तस्मिन् प्रविष्टः भवति, अतः तस्य ङादित्वं न शङ्कनीयम्। कुतः? अल्विधित्वात् स्थानिनः, नाम प्रकृते अल्विधिः वर्तते। अल्विधित्वात् स्थानिनः ङेः ङकारस्य, नाम अल्विधिः वर्तते इति कृत्वा स्थानीयः वर्तते ङि प्रत्यये
ङकारः तस्य ङकारस्य आदित्वेन आश्रयणात् नाम सः तस्य ङि इत्यस्य आदित्वं भजते, तस्य तस्य आदिः प्रथमः वर्णः वर्तते, किञ्च अल् रूपः वर्तते। अत्र अल् विधिः वर्तते। अल् विधौ तु स्थानिवद्भावः न भवति इति अस्माभिः पूर्वं पठितं वर्तते। एवं खलु। अपि च अत्र स्थानिवद्भावः भवति वा न वा इति तु अग्रे ज्ञास्यते, परन्तु सद्यः स्थानिवद्भावः अल्विधित्वात् प्रकृते न प्रवर्तते इति उच्यते। यदि घेर्ङि इति एतावदेव सूत्रं क्रियते। अग्रे कथयति इद्ग्रहणे तु स्थानिवद्भावः सम्भवति। नाम इद्ग्रहणं यदि घेर्ङिति इत्यस्मिन् सूत्रे कृतं तर्हि तद् इद्ग्रहणसामर्थ्यात् अथवा इद्ग्रहणे सति स्थानिवद्भावस्य अत्र प्रवृत्तिः भवत्येव। कुतः? अग्रे तत्र युक्तिः प्रदर्शयन्नस्ति। अनुबन्धकार्ये कर्तव्ये अनल् विधौ इति निषेधाभावात्। अनुबन्धकार्यं यत्र कर्तव्यं वर्तते तत्र अनल् विधौ नाम इति निषेधः यः तत्र उक्तः स्थानिवत्सूत्रे, तस्य निषेधस्य प्रवृत्तिः न भवति। एवं खलु। निषेधाभावात् आमादेशदशायां नाम ङी स्थाने ङेरां नद्यां नीभ्यः इत्यनेन यः आम इति आदेशः क्रियते तदवस्थायां ङेर् ङकारस्य नाम ङी प्रत्ययस्य यः ङकारः वर्तते तस्य इत् संज्ञालोपाभ्याम् अपहृतत्वेन नाम यः ङकारः भवति तस्य इत् संज्ञा भवति तत्र लशक्वतद्धिते इत्यनेन, अपि च तस्य इत् संज्ञानन्तरं लोपः भवति, अतः इत् संज्ञालोपाभ्याम् उभाभ्यां तस्य अपहरणं क्रियते। कथयति नाम अपहृतत्वेन अदर्शनं भवति, तस्य लोपः इति कथयामः खलु। अपहृतत्वेन आं स्थान्यल्त्वाभावात् नाम आमः स्थानीभूतः सः अल् ङकारः न तिष्ठति इति कृत्वा अभावात् अनुबन्धानाम् अनेकान्तत्वात् नाम अनुबन्धाः ये भवन्ति ते अनेकान्ताः भवन्ति इति कश्चन पक्षः। अनेकान्तः एकान्तः नाम अवयवः, अनेकान्तः नाम अनवयवः इति। एकान्तशब्दः अवयवार्थे तत्र व्याकरणशास्त्रे व्याकरणपरिभाषाशास्त्रे उपयुज्यते। तच्च सोऽपि विषयः अस्माभिः अग्रे पठिष्यते। सद्यः उद्ग्रन्थस्थः एषः विषयः इति कृत्वा किञ्चिदिवत्र उच्यते। नाम अनुबन्धाः ये भवन्ति ते सावयवकाः न भवन्ति, ते तु अनवयवकाः एव भवन्ति। नाम येन सह युक्ताः भवन्ति तेषाम् अवयवरूपाः ते न भवन्ति। अतः प्रकृते ङि इत्यत्र यः ङकारः वर्तते सः ङि इत्यस्य प्रत्ययस्य अवयवरूपः नास्ति। तस्य तु किञ्च तस्य तु इतसंज्ञया अपि च संज्ञायाः परं लोपः भवति, तस्य तत्र अस्तित्वमेव न तिष्ठति। अतः तथापि तत्र सः स्थानिवद्भावं सम्प्राप्नोति एव। तत्र घेर्ङिति इत्यत्र इद्ग्रहणं प्रयोजनम्, इद्ग्रहणं ज्ञापकं भवति। यत् अनुबन्धकार्ये कर्तव्ये अनल्विधौ इति निषेधः न प्रवर्तते इति। नाम स्थानिवद्भावेन नाम प्रकृते इद्ग्रहणे कृते सति स्थानिवद्भावः सम्भवत्येव इति प्रतिपाद्यते। अनुबन्धाः एकान्ताः इत्यपि कश्चन पक्षः वर्तते। एकान्ताः नाम अवयवरूपाः, नाम येन सह युक्ताः भवन्ति तस्य अवयवरूपाः भवन्ति इत्यपि तत्र कश्चन पक्षः उक्तः वर्तते। अतः तस्य पक्षस्य विषये अग्रे कथयन्नस्ति। किम् इति चेत् एकान्तत्वपक्षे अपि नाम अयं पक्षः अपि यदि आश्रीयते
नाम अनुबन्धाः येन सह युक्ताः वर्तन्ते तस्य एव अवयवरूपाः भवन्ति इति चेत् कथयति अल्ग्रहणेन अनुबन्धस्य ग्रहणं न भवति। नाम तत्र अल्ग्रहणं तत्र अल्विधौ अल्ग्रहणं यत् कृतं वर्तते तेन अनुबन्धस्य ग्रहणं न भवति। कुतः न भवति इति चेत् अग्रे उच्यते अनेकाल् सर्वस्य इत्यत्र षिद्ग्रहणात् ज्ञापकात् इति। नाम अनेकाल् सर्वस्य इत्यत्र षिद्ग्रहणम् अत्र ज्ञापकं भवति यत् एकान्तत्वपक्षे नाम तत्र अनुबन्धानां सावयवकत्वपक्षे अलग्रहणेन अनुबन्धस्य ग्रहणम् अर्थात् इतसंज्ञकस्य ग्रहणं न भवति। तत्र अनेकाल् सर्वस्य इत्यस्मिन् सूत्रे षिद्ग्रहणम् एव ज्ञापकं भवति इत्युच्यते। कथयति अन्यथा इदम इष् तत्र इतः इति प्रयोगे इदम् इति मूलशब्दः भवति तस्य स्थाने इष् इति आदेशः क्रियते। इष् इति समग्रस्य इदम् इत्यस्य स्थाने एषः आदेशः प्रवर्तते। कथयति इदम् इष् इत्यादिशितां नाम एतादृशाः ये शितः वर्तन्ते आदेशाः प्रकृते इदम् इत्यत्र व्याख्यात्र मकारः यः वर्तते सः हल्त्वेन पठितः वर्तते वस्तुतः इदमः इति वर्तते तत्र विसर्गलोपः भवति अतः तत् परिष्कुर्वन्तु इदम इष् अर्थात् इदमः अर्थात् इदम् इत्यस्य स्थाने इष् इति भवति इति कथयति इत्यादिशितां शकारानुबन्धेन सह अनेकाल्त्वादेव सिद्धे किं तेन नाम शकारानुबन्धेन सह एव तत्र अनेकाल्त्वात् भवति खलु अतः किं तेन अर्थात् षिद्ग्रहणेन तर्हि किं प्रयोजनं स्यात् अतः षिद्ग्रहणं व्यर्थं सत् इदं ज्ञापयति यत् एकान्तत्वपक्षे अपि अलग्रहणेन अनुबन्धस्य ग्रहणं तु न भवति इति। अपि च कथयति अत एव तिवाद्यादेशेषु पित्वादिसिद्ध्यति इति। नाम इति कृत्वा एव तत्र नाम अनुबन्धकार्ये कृते अनल्विधौ इति निषेधः न भवति इति कृत्वा एव तत्र तिवाद्यादेषु नाम तिपां स्थाने ये आदेशाः क्रियन्ते तेषु पित्वधर्मप्रवेशोऽपि भवति नाम तेषां पित्वमपि सिद्ध्यति इति भावः। यतः तिपः स्थाने णल् इति विधानं क्रियते तर्हि सः णल् पिदपि भवति यतः पितः तिपः स्थाने तस्य विधानं कृतं भवति। तेषां नाम तिवादीनां स्थाने ये आदेशाः क्रियन्ते तेषां पित्वादिकं किं प्रयोजनकम् इति तु तिङन्ताधिकारे इतोपि स्फुटीभविष्यति। अग्रे कथयति अत एव सेर्ह्यपिच्च इत्यत्र अपित् इति अर्थवत् सेः हि स्यात् सः च अपित् भवति। पश्यन्तु तत्र नाम देहि इत्यादिषु लोट मध्यम पुरुष एकवचनादिषु तत्र सिप् इति प्रत्ययः भवति तस्य स्थाने हि आदेशः क्रियते सः हि आदेशः पित् भवति नाम तत्र सिपः पिद्धर्मः यः वर्तते सः स्थानिवद्भावमाश्रित्य तस्मिन् हौ प्रविशति अर्थात् हि इति आदेशे प्रविशति सः तत्र पित् नापेक्षितः भवति इति कृत्वा एव सेर्ह्यपिच्च इत्यनेन तस्य पितः अपित्करणाय अपित् इति वचनम् उच्यते नाम सेः स्थाने यः हि विहितः सः पित् न भवति सः अपित् भवति अतः अपित्करणमपि अर्थवत् नाम तत्र सार्थकत्वं भजते। अन्यथा कथयति अग्रे अन्यथा पित्कार्यस्य अल्विधित्वात् तत्र नाम पित्कार्यं यद् वर्तते तद् अल्विधित्वं भजते स्थानिवद्भावस्य एव अप्रसक्त्या
प्रकृत्या नाम स्थानिवद्भावस्य एव तत्र प्रवृत्तिः न भवति इति कृत्वा हेः पित्वस्य एव अप्रसक्तौ नाम हि इति आदेशः यः वर्तते तस्य पित्वस्य एव अप्रसक्तिः भवति नाम सम्प्राप्तिर्न भवति किं तन्निषेधेन नाम शीर्षपिच्च इत्यत्र अपित् इति निषेधेन किं प्रयोजनम् अतः एतत् सर्वमपि शास्त्रीयं व्यवहारं दृष्ट्वा ज्ञायते यत् तत्र अनुबन्धकार्ये कर्तव्ये अनल्विधौ इति निषेधः न भवति तच्च प्रकृते इदग्रहणेन ज्ञापितं वर्तते इदग्रहणेन स्थानिवद्भावः सम्भवत्येव घेरङि इति एतावदेव यदि उच्येत तर्हि स्थानिवद्भावस्य करणेन आमः च ङित्वसम्पादने तत्र बाधः स्यात् इति एषः विचारः अत्र उद्ग्रन्थस्थः स्वीकृतः उद्ग्रन्थस्थं विचारम् आदाय कश्चन विचारः अत्र मूलातिरिक्तः अपि व्याख्यात्रा उपस्थापितः ततः च अन्ते तस्य सन्दर्भः अपि तेन प्रदत्तः इति तदिदं स्थानिवत्सूत्रे शब्देन्दुशेखरे प्रपञ्चितम् नागेशभट्टेन रचिते शब्देन्दुशेखरे अयं विचारः तत्र कृतः वर्तते इति भावः अतः अत्र यथा व्याख्यात्रा उक्तं तस्य सामान्यतया समन्वयनपूर्वकम् अस्माभिरपि भवतां पुरतः किञ्चित् अत्र उक्तम् अत्र भवताम् इतोपि विस्तरेण यदि जिज्ञासाः स्युः तर्हि अवश्यमेव तत्र शब्देन्दुशेखरग्रन्थः उद्घाट्य द्रष्टव्यः तत्र इतोपि विस्तरेण अस्य विचारस्य प्रतिपादनं कृतं स्यात् सद्यः तु एतावता इदं पर्याप्तम् तर्हि सम्पन्ना एषा चतुर्थी विभक्तिः अधुना उपक्रमः पञ्चम्याः विभक्तेः तत्र कथयति व्याख्याता गुणे कृत इति मूलं प्रति इंगितं करोति मूलं पश्यामः घेरङिति इति गुणे कृते इति नाम पञ्चमी विभक्तिः वर्तते वस्तुतः एषः तु षष्ठी एकवचनस्य विषये अपि कथयन् अस्ति युगपत् कथयिष्यति अग्रे तत्र पञ्चम्यां विभक्तौ हरि ङि क्षन्तव्यं हरि ङसि षष्ठ्यां च विभक्तौ एकवचने हरि ङस् पञ्चमी द्विवचने तु क्लेशः नास्ति यथा चतुर्थी द्विवचनस्य रूपं हरिभ्याम् इति साधितं तद्वदेव पञ्चमी द्विवचने अपि हरिभ्याम् इति रूपं सिद्धं भवति एवमेव पञ्चमी बहुवचने अपि यथा चतुर्थी बहुवचने हरिभ्यः इति रूपं साधितं तद्वद् पञ्चमी बहुवचने अपि हरिभ्यः इति रूपम् अस्माभिः साधयितुं शक्यते नास्ति क्लेशः विशेषः पञ्चमी विभक्तेः एकवचने षष्ठ्याः विभक्तेश्च एकवचने भवति अतः तत्र तदेव हरि ङसि ङसि इत्यस्यापि अस् इत्येव अवशिष्यते षष्ठीविभक्तेः एकवचने ङस् इत्यस्यापि अस् इत्येव अवशिष्यते अतः उभयत्रापि अस् इति एव लाभः नाम मूलस्थितिः उभयत्रापि समाना हरि अस् निष्पन्नं रूपमपि समानमेव अत्र लप्स्यते मूले उक्तं घेरङिति गुणे कृते अर्थात् उभयत्रापि हरि अस् इत्यवस्थायां ङसीति प्रत्ययः ङस् इति प्रत्ययश्च ङित् भवति इति कृत्वा घेरङिति इत्यनेन सूत्रेण तत्र हरि इत्यस्य यः इकारः वर्तते तस्य गुणः विधीयते अतः हरे
अस् इति स्थितिः उभयत्रापि लभ्यते इति। ततः तत्र अग्रे किं कर्तव्यम् इति कथयति। व्याख्याता कथयति ङसि ङसोरिति शेषः, नाम ङसि परतः ङसि प्रत्यये परतः ङस् प्रत्यये च परतः तत्र गुणे कृते कथयति अग्रे हरे अस् इति स्थिते। सम्यक्। अपदान्तत्वात् नाम हरे इत्यत्र यः एकारः वर्तते सः पदान्तः नास्ति, कस्यचित् पदस्य अन्ते नास्ति इति कृत्वा कथयति अग्रे एङः पदान्तादति इति सूत्रं पूर्वं पठितं खलु तत्र हरेव इत्यादिषु। कथयति एङः पदान्तादति इति पूर्वरूपे अप्राप्ते अयादेशे प्राप्ते इति पूर्वरूपे अप्राप्ते अयादेशे प्राप्ते सत्यं। नाम एङः पदान्तादति इत्यनेन पूर्वरूपम् अत्र न सम्भवति। कुतः न सम्भवति? यतः प्रकृते यः विद्यते एकारः सः एकारः पदान्तस्थः नास्ति, पदस्य अन्ते नास्ति इति कृत्वा तस्य तत्र नाम तत्र पूर्वरूपं न भवितुमर्हति। तर्हि एङः पदान्तादति इत्यस्य प्रवृत्तिः यदि न स्यात् तर्हि प्रकृते अयादेशः प्राप्तः भवति। अयादेशः तु यदि स्यात् तर्हि तत्र हरय अस् हरयस् हरयः इति अनिष्टं रूपम् अत्र स्यात्। यथा प्रथमाविभक्तेः बहुवचने अस्माभिः दृष्टं तद्वद् अत्रापि अनिष्टं रूपं स्यात्। प्रयोगस्तु उभयत्रापि हरेः इत्यत्र इत्येव अपेक्षितः। कथयति अयादेशे प्राप्ते ततः सूत्रम् आरभ्यते ङसि ङसोश्च इति। तत्र सूत्रे द्वे पदे स्तः ङसि ङसोः इति। तत्र षष्ठीविभक्तेः द्विवचनान्तं पदं भवति ङसिश्च ङश्च ङसि ङसौ तयोः ङसि ङसोः इतरेतरयोगद्वन्द्वसमासः च अत्र भवति। च इति तु अव्ययपदं भवति इत्युक्तमेव। ततः प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं। व्याख्याता कथयति एङः पदान्तात् इत्यतः एङ् इति नाम तस्मात् सूत्रात् एङः इति अनुवर्तते। तस्मिन्नेव सूत्रे अति इत्यपि खलु वर्तते, अतः तत्र अति इत्यस्यापि अनुवर्तनं भवति इति कृत्वा कथयति अतीति च अनुवर्तते इति। अपि च किं किम् अनुवर्तते कथयति अमिपूर्वः इत्यतः पूर्व इत्यनुवर्तते, नाम तस्मात् पूर्व इत्यस्यापि अनुवर्तनम् अत्र वर्तते। सम्यक्। अग्रे कथयति एकः पूर्वपरयोः इत्यधिकृतम्। एकः पूर्वपरयोः इत्यस्य च अधिकारः अत्र वर्तते। समीचीनं। तदाह नाम एतावत् सर्वम् अनुवृत्त्यादिविचारं बुद्धौ निधाय तदनन्तरं सूत्रार्थं कथयति एङो ङसि ङसोरित्यादिना मूले पश्यन्तु। एङः एङो नाम एङ् इत्यस्य स्थाने नैव एङ इत्यस्मात् परतः यतः पञ्चमी तत्र एङः इति। ङसि ङसोः नाम ङसि इति प्रत्ययः यदा एङ् इत्यस्मात् परतः भवति अर्थात् एङ् इत्यस्मिन् प्रत्याहारे विद्यमानात् वर्णात् परतः यदा ङसि इति प्रत्ययः भवति अथवा ङस् इति प्रत्ययः भवति ङसि ङसोः अतिपरे नाम तयोः अपि अकारः परतः अपेक्षितः। समग्रः ङस् इति प्रत्ययः ङसि इति प्रत्ययः अथवा ङस् इति प्रत्ययः न, परन्तु तेषु विद्यमानः यः वर्तते आद्यः अकारः
तस्मिन् अकारे परतः ङसि इत्यस्य यः अकारः ङस् इत्यस्य च यः अकारः तस्मिन् अकारे परतः अतएव ङसिङसोः इत्यत्र षष्ठी इत्युक्तं सा च अवयवषष्ठी अर्थात् अनयोः यः अकारः तस्य स्थाने इति भावः समीचीनम् ततः उच्यते पूर्वरूपम् एकादेशः स्यात् नाम पूर्वपरयोः स्थाने पूर्वरूपम् इत्याख्यः एकादेशः भवति इति पूर्वरूपैकादेशः इति भावः अग्रे कथयति हरेः इति मूले उक्तं खलु हरेः नाम प्रथमः हरेः इति प्रयोगः पञ्चमी एकवचनान्तः द्वितीयः हरेः इति प्रयोगः षष्ठी एकवचनान्तः तर्हि तदेव हरे अस् इत्यवस्थायां तत्र एकार अकारयोः स्थाने पूर्वरूपं भवति पूर्वश्च अत्र एकारः वर्तते अतः एकारस्य एव रूपम् अत्र भवति अतः हर् ए स् सस्य ऋत्वविसर्गे सति तदेव व्याख्यातः अग्रे कथयन् अस्ति पूर्वरूपे ऋत्वविसर्गौ सस्य ऋत्वविसर्गे सति हरेः इति रूपं च तत्र सिद्धं भवति सम्यक् अग्रे कथयति पञ्चम्येकवचनस्य षष्ठ्येकवचनस्य च रूपम् एतत् इति यद् रूपद्वयं मूले प्रदत्तं वर्तते इति भावः समीचीनम् तर्हि पञ्चमी एकवचनस्य षष्ठी एकवचनस्य च रूपद्वयं सिद्धं पञ्चमी द्विवचनस्य पञ्चमी बहुवचनस्य च तु पूर्वम् उक्तमेव अग्रे कथयति यद्यपि ङसिङसौ द्वौ एवं खलु ङसि इति एकः प्रत्ययः पञ्चमी एकवचने ङस् इति अपरः प्रत्ययः षष्ठी एकवचने अपि च किं कथयति एङौ च द्वौ एङौ अपि द्वौ स्तः एङ् इति प्रत्याहारः एकः परन्तु तस्मिन् वर्णाः कति इति चेत् तत्र द्वौ एव वर्णौ स्तः एकः एकारः अपरः ओकारः एवं खलु कथयति अग्रे तथापि न यथासङ्ख्यमिष्यते इति नाम तथापि अत्र यथासङ्ख्यनियमः नाम यथासङ्ख्यमनुदेशः समानाम् एचो यवायावः इतिवत् यथासङ्ख्यनियमः ङसिङसोश्च इत्यत्र नेष्यते एवं खलु अन्यथा एकारात् ङसि प्रत्ययः यदा परतः भवति तदा एव पूर्वरूपं स्यात् ओकाराच्च ङस् प्रत्ययः यदा परतः भवति तदा एव पूर्वरूपं स्यात् गुरोः इत्यादिषु षष्ठीविभक्तेः एकवचने ङसि परतः तु हरेः इत्यादि रूपाणां सिद्धिः न स्यात् यदि यथासङ्ख्यनियमः अत्र प्रवृत्तः अतः यथासङ्ख्यमनुदेशः समानाम् इत्यनेन यथासङ्ख्यनियमस्य अत्र प्रवृत्तिः न भवति यथासङ्ख्यमिति नियमस्य प्रवृत्तिः अत्र न भवति कुतः कथयति यथासङ्ख्यमनुदेशः समानां स्वरितेन इति सूत्रच्छेदम् अभ्युपगम्य एवं खलु नाम एवं रीत्या अत्र सूत्रच्छेदः अवगन्तव्यः तत्र अष्टाध्याय्याः क्रमे यथासङ्ख्यमनुदेशः समानाम् इति सूत्रं पूर्वं भवति खलु तदनन्तरं तत्र स्वरितेनाधिकारः इति च अग्रिमं सूत्रं भवति एवं खलु तर्हि तत्र सूत्रच्छेदः इत्थं ज्ञातव्यः नाम यथासङ्ख्यमनुदेशः समानां स्वरितेन एवं रीत्या अत्र एकं सूत्रं ज्ञेयम् एवं रीत्या एकसूत्रस्वीकारे कथं वा अत्र यथासङ्ख्यनियमः परिहृतः भवति इत्येतस्मिन् विषये वयं तत्र अग्रिमे पाठे पठिष्यामः अद्यतनपाठे यथासङ्ख्यनियमः अत्र नापेक्षितः कुतः नापेक्षितः इति तु अग्रे ज्ञास्यामः अतः तान् विषयान् अग्रे पठिष्यामः
स्पष्टताम् अग्रे पाठे करिष्यामः। सद्यः यथासङ्ख्यनियमः नापेक्षितः अत्र इत्येव सद्यः बुद्धौ स्थापयामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र षष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।